ದಕ್ಷಿಣಾಮ್ನಾಯ ಶೃಂಗೇರಿ ಶಾರದಾ ಪೀಠಾಧೀಶ್ವರರಾದ ಅನಂತಶ್ರೀ ವಿಭೂಷಿತ ಜಗದ್ಗುರು ಶ್ರೀ ಶ್ರೀ ತೀರ್ಥ ಮಹಾಸ್ವಾಮಿಗಳವರ ಚರಣಾರವಿಂದಗಳಲ್ಲಿ ಸಾಷ್ಟಾಂಗ ಪ್ರಣಾಮಗಳನ್ನು ಸಮರ್ಪಿಸುತ್ತಾ ತತ್ಕರಕಮಲ ಸಂಜಾತರಾದ ಅನಂತಶ್ರೀ ವಿಭೂಷಿತ ಜಗದ್ಗುರು ಶ್ರೀ ವಿಧುಶೇಖರ ಭಾರತಿ ಮಹಾಸ್ವಾಮಿಗಳವರ ಚರಣಾರವಿಂದ ಸಾಷ್ಟಾಂಗ ಪ್ರಣಾಮಗಳನ್ನು ಸಮರ್ಪಿಸುತ್ತಾ ಗುರುತ್ರಯ ಸಂಸ್ಮರಣಂ ಎಂಬ ಈ ಸಭಾ ಕಾರ್ಯಕ್ರಮವನ್ನು ಜಗದ್ಗುರು ಮಹಾಸ್ವಾಮಿಗಳವರ ಅಪ್ಪಣೆಯೊಂದಿಗೆ ಪ್ರಾರಂಭಿಸುತ್ತಿದ್ದೇನೆ ಮೊದಲಿಗೆ ವೇದಘೋಷ ಶ್ರೀಮಠದ ವೇದ ವಿದ್ವಾಂಸರಿಂದ ಓಂ ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ ಹರಿ ಓಂ सूरो व पृत्सुकासुचित् देवानाय इन्मनो यजमान ये इयक्षत्यभि न यज्मनोऽभुवत् न यजमान न सुन्वा न देवजो स तत्र सुवीर्यमुतत्यधा स्वस्मिनम् न किष्टम् कर्म नानसन्न प्रजोषन्नो सति उपक्षरन्ति सिन्ध वोमजो भुव ईजानं च यक्ष्यमानञ्च धेनवः पृणन्तम् च च श्रवस्य वो धृतस्य धाना उपयन्ति विश्वतः सोमा रुद्रा विबुहतम् विशोची ममी भाजा नो गजमा विवेश आरे बाधेथान्निम् परातैः कृतञ्चि तेनः ते प्रमुक्तमस्मत् सोमा रुद्राजुपमेतान्यस्मे विश्वा तनु शुभे स धत्तम् अवस्यलम् मुञ्जतम् यन्नो अस्ति तनो सुबद्धम् कृतमे अस्मत् शोभापूषण जनना रजीनाञ्जनना दिवो जनना पृथिव्याः जातौ विश्वस्य भुवनस्य गोपौ देवा अकृण्वन्न मृतस्य नाभिम् इमौ देवौ जा जायमानौ दुषन्ते मौ तमा पुंसि आभ्यामिन्द्रः पक्व वादा मामा स्वन्तः सो हरिः ॐ प्रार्थने कुमारी शारदा इन्द शरणु विद्या वर शरणु न त रक्षका शरणु शारद पीठ ददि परे शरणुधर्मो धर्मो धारका, धारका। बाल्यदल्यशृङ्गगिरि अलि योगिविद्यातीर्थरा कराम्बुजसञ्जातरादिरि रे तुलोकद बन्धव तेलि काशि तपव विद्येकु पसी मरळि बन् शरणु विद्यारण्ययति वर शरणुनतजनरक्षक शरणु शारदा पीठ पर। धर्मो धारका शरणु धर्मो धारका न धर्मद रक्षे गिर राजवा विजयनगर दि स्थापि सलि जनरहितवनुकिरि राजपालने गागि चिन्नद मलय सुरिदवन्द्य रे राजरागिसि इह विरक्ति शरणु विद्यारण्ययति वर शरणुनत जनरक्षक शरणु शारदा पीठ दधि शरणु धर्मो धारक धर्मो धारका वेदभाष्यचिसि लोकके तत्त्वमार्गवबोधिसि पञ्चदशी मोदलाद उत्तमग्रन्थराशि निर्मिसि जगदगुरुश्रीशङ्करार्यर निज चरित्र्य विरचिसि जनगणज्ञानवनुनीगिसि लोकपूज्यते पडेदिरि विद्यारण्ययति वर नत जनरक्षका शरणु शारद पीठ दधि परे शरणु धारक शरणुधर्मो धारका देशदल्लिढधर्मज्योति बेळगि महिमे असारुता शृङ्गगिरि अद्वैतपीठदि मेरदयति वरनमिसुता शरणु बन्दिह मूर्खभक्तन सलहिरनुत बेडुता निम्मस्तुति अनुभक्ति इन्दनि माडि चरणके वन्दीपे शरणुविद्यारण्ययतिवर शरणुनत जनरक्षयका शरणु शारद पीठदधिपरे शरणुधर्मो धारका शरणुधर्मो धारक शरणु धर्मो धारक शरणु धर्मो धारक